वराह पुराणम् पञ्चाशीत्यधिकशततमोऽध्यायः कांस्यार्चास्थापनम् तद्विधानम् पूजनप्रकारस्तत्फलम् च श्रीवराह उवाच कांस्येन प्रतिमां कृत्वा स्वरूपां सुप्रतिष्ठिताम् सर्वांगावयवैर्युक्तां विमलां कर्म निर्मितां ज्येष्ठायां चैव नक्षत्रे मम वेश्मण्योपाणयेत् गीतवादित्रशब्देन बहुभिर्मङ्गलैस्तथा अर्घ्यं गृह्य यथान्यायम् इमं मन्त्रमुदाहरेत् योऽसौ भवान् सर्वयज्ञेषु पूज्यो ध्येयो गोप्ता विश्वकामो महात्मा प्रसन्नात्मा भगवान् मे प्रसन्नः सुपूजितस्तिष्ठ हे लोकनाथ अर्घ्यं दत्त्वा यथान्यायं स्थापयेद्धो दुङ्मुखः यथान्यायेन संस्थाप्य कुर्याच्चैवाधिवासनम् चतुरकलशांश्चैव पञ्चगव्यसमन्वितान् सर्वगन्धैश्च लाजैश्च मधुना च विशेषतः चतुरकलशान् पूर्य स्नानार्थं मे समन्त्रकम् ततश्चास्तङ्गते सूर्ये शुद्धैर्भागवतैः सह कुर्यात् संस्थापनं तत्र ममार्चायास्तु पूजकः गृहीत्वा कलशांस्तत्र शुद्धान् भागवतांस्तथा नमो नारायणायेति उक्त्वा मन्त्रमुदाहरे मन्त्रः आधिर्भवान् ब्रह्म युगान्तकल्पः सर्वेषु कालेष्वपि कल्पभूतः एको भवान् नास्ति कश्चित् द्वितीय एको भवान् नास्ति कश्चित् द्वितीय उपागतस्तिष्ठ हि लोकनाथ विकार अविकार अकार सकार शकार शकार स्वच्छन्दरूपः क्षरमक्षरं धृतिरूप आरूपमिति नाम पुरुषोत्तमायेति व्यतीतायां तु शर्वर्याम् उदिते च दिवाकरे अश्वेन च मुहूर्तेन प्राप्ते मूलेषु चोत्तरे पूर्वोक्तेषु विधानेन मम शास्त्राणुदर्शिनां स्थापयेद्वारमूले तु मम वेश्मणि सुन्दरी सर्वशान्त्युदकं गृह्य सर्वगन्धफलानि च नमो नारायणायेति उक्त्वा मन्त्रमुदाहरेत् मन्त्रः ॐ इन्द्रो भवांस्त्वं च यमः कुबेरो जलेश्वरः सोमः बृहस्पति च शुक्रशनैश्चर बुधौ सह संहितय शुक्रशनैश्चर बुधौ सह संहिकेय केतु रविश्चैव धरात्मज स्वम् केतु रविश्चैव धरात्मजस्त्वम्
तथैव सर्वौषधयो जलानि वायुश्च पृथ्वी च स वायुसारथिः नागाः यक्षाश्च दिशश्च सर्वास्तस्मै नमस्ते पुरुषोत्तमाय इति। अनेनैव तो मन्त्रेण कृत्वा कर्म सुपुष्कलम् मम तां प्रति मां गृह्य ततो वेश्मन्योपानयेत् एकान्ते स्नापयेन्मां च जलैः पूर्वाभिमन्त्रितैः प्रगृह्य कलशेभ्यश्च जलं गन्धसमन्वितम् गात्र संशोधनार्थाय इमं मन्त्रमुदाहरेत् मन्त्रा सरांसि एते च समस्तसागरा नद्यश्च तीर्थानि च पुष्कराणि आयान्तु तान्येव तव प्रसादाच्छुद्धस् ये च मे स्युः पुरुषोत्तमाय इति शुद्धयै च मे स्युः पुरुषोत्तमाय इति एवं मां स्नाप्य विधिना मम कर्माणुसारिणः एवं न्यायेन मां तत्र अर्चयित्वा यथोचितम् गन्धधूपादिभिश्चैव यथा विभवशक्तितः पश्चाद्वस्त्राणि मे दद्यान् मम गात्रसुकाणि च तान्यानयित्वा वस्त्राणि ममाग्रे स्थापयेन्नरः उभौ तौ चरणौ नत्वा इमं मन्त्रमुदाहरेत् मन्त्रः वस्त्राणि देवेन्द्र मया हृतानि सूक्ष्माणि सौम्याणि सुखावहाणि गात्रस्य सन्तुष्टिकराणि तुभ्यं गृह्णीष्व देवेश सुलोकनाथ वेदोपवेद ऋग्वेद यजुर्वेद सामवेद अथर्वणवेद संस्तुत इति नमः परम्परायेति अर्चितालङ्कृतं कृत्वा पूर्वं यायेन सुन्दरी पश्चान्मे प्रापणं दद्यान् मन्त्रवद्विधिपूर्वकम् दत्त्वा प्रापणकं तत्र दद्यादाचमानं ततः शान्तिपाठश्च वैकार्यो मन्त्रेण नेन सुन्दरी विद्या सर्वे ब्रह्म च ब्राह्मणाश्च ग्रहा सर्वे सरितः सागराश्च इन्द्राद्यष्टो लोकपालाश्च सर्वे पूर्वोक्ता ये सर्वशान्तिं च कुर्युः आयामयमकामदमवाम ॐ नमः पुरुषोत्तमायेति सूत्रम् तेष्वे ओपचारेषु मम कुर्यात् प्रदक्षिणम् अभिवादनं स्तुतिं चापि कृत्वा भागवतां शुचीन् सम्पूज्य ब्राह्मणान् पश्चात् भोजयेत् पायसादिभिः तेभ्यः शान्त्युदकं गृह्य द्विजेभ्यः कमलेक्षणे दद्यादभ्युक्षणं मह्यं तेनाहं पूजितो भवम् स
सर्वान् विसर्जयित्वा तो कुर्याद् वै गुरु पूजनम् अंगुलीयक वासोभिर् दान सम्माननादिभिः यो गुरुं पूजयेद् भूमे भक्ति युक्तेन चेतसा तेनाहं पूजितो देवी एवमित्तन्न संशयः ब्राह्मणान् मम भक्तांश गुरुंश्चैव हि निन्दति नाशयिष्यामि तं देवी सत्यमते ब्रवीमि ते जलस्य बिन्दवो यावन् मम गात्रेषु तिष्ठति तावद्वर्ष सहस्राणि मम लोकेषु तिष्ठति य एतेन विधानेन स्थापयिष्यति मां नरः तारितं च कुलं तेन पितृजं मातृजं तथा एतत्ते कथितं भद्रे कांस्येन स्थापनं मम कथयिष्यामि ते एवं रौप्येन स्थापनं मम इति श्रीवराहपुराणे कांस्य प्रतिमा स्थापन विधिर्नाम 85 अधिक 100 तमोऽध्यायः।